ఏకాదశస్తవకः పాదాదికేశాంతవర్ణనం ఆర్యావృత్తం. ఇందులో పాదాల నుండి కేశాల వరకు వర్ణన అమ్మవారిది. దశకేతునా ప్రయుక్త సమ్మోహన చూర్ణముష్టిరీశానే నరహాసోధరదుహితుః కరోతి భువనం వసేస్మాకం ఉపజీవద్భిః కాంతే లేశాంस्ते जगति सुन्दरैर्भावैः उपमितुमङ्गानि तव प्रायो लज्जेम्बयतमानः अगतं सपल्लवतुलां विभ्राणां श्रुतिनतभ्रुवश्शिरसि चरणं व्रजामि शरणं वामं कामारिललनायाः शङ्करनयनोन्मादन मतिमधुरं भाति मतिमतावन्ये जङ्घायुगं भवत्याः कुसुमः पृषक्तस्य सर्वस्वम् एकैकलोकने द्वय अन्योन्यस्मरणहेतुतामेति देवि भवस्य तवोरुचण्डाचलेन्द्रवदनस्य नाकोवलग्नमीश्वरि कटिरवनिद्भोगिनां जगन्नाभिः पुच्छो न केवलं ते बहिरपि वपुषि त्रयो लोकाः मन्ये महाकृपाणां तव वेणीमजलपुत्री मदनस्य असिधेनुकां विशङ्के निशितकराग्रां तुरोमालिं विरधवदनेन पीतं षड्वदनेनाथ सकलभुवनेन अक्षय्यक्षीरामृतमुम्बाय कुचयुगं जयते जगदम्बलम्बमाना पाशद्वितये तवागलाद् भाति सान्द्रग्रथितमनोज्ञा प्रसूनमाले वधुरयुगली जानन्ति शक्तिमसुरा सुषमा सख्यो वदान्यतां ऋषयः उदुतां तवाम्भपाणि श्रीरसदेवः पुरां भक्ताभृता कम्बुशत्रुगम्ब जगतां मणिवेषोरुत्सृजाकृता कल्पः कण्ठो नभस्वरस्ते धूजति दन्नादोर्नयनकर्णहितः हरकान्ते वदनन्ते दशं दशं वतंसशीतांशु पूर्णो ह्यवापत्कुशतां प्रायेणासूयया शुष्कः चन्द्रं रणाय सकला चपला श्रीवदनजातिराव्ययतां तं तु महसामुखं ते महेशकान्ते दिगायैकं वदनकमलं तवेश्वरि कमलजयादर्पितं सुधाभानुं निश्चित्य कमलजाते रमलं महदाजहारयशः लावण्यमलं दाशात् भमद्भावलोकबिम्भरं परिता मुग्धं मुखारविन्दं जयति नवाधीशनन्दिन्याः शुद्धेन्दुस्सारनिर्मिता मत्स्यार्थं ते भवानि भालमयं सकलरमणीयसारे निर्मितमर्थान्तरं विधिना वदनं तवाद्विदुः तद्विजिताय नताय शीतकिरणाय द्वारपदवीं प्रददा मह्यमिह दरहासनामधरः ते वदन्तु सन्तो नयनं ताटङ्कमालयम्
कवयो वयं वदामा सितमहसं देवि हासं बिम्बाधरस्य शोभा मम्बायाः पोनुवर्णयितुमीष्टे अन्तरप्रिया प्रविश्य प्रमथपतेर्वितनुते रागं गणपतये स्तनगतयोः पदकमले सप्तलोकभक्तेभ्यः अधरपुटे त्रिपुरजिते दधासि पीयूषमम्बत्वं गणपतये स्तनघटयोः पदकमले सप्तलोकभक्तेभ्यः अधरपुटे त्रिपुरजिते दधासि पीयूषमम्बत्वं गणपतये स्तनघटयोः पदकमले सप्तलोकभक्तेभ्यः अधरपुटे त्रिपुरजिते दधासि पीयूषमम्बत्वं दृक्पीयूषतटिन्यां नासासेतो विनिर्मते विधिना भासां भवति शिवे ते मुखे विहारो निरातङ्कः कमलाविलासभवनं करुणाकेळीगुहं च कमनीये हरदयिते विनतहिते नयने ते जननि विजयेते सर्वाण्यप्यङ्गानि श्रीमन्तितवेन्दुचूडकुलकान्ते कविनीशविनुतिः पात्रे श्रोत्रे देवि श्रियावेव अपि कुटिलमलिनमुग्ध स्तवकेशः पुत्रीगोत्रसूत्राम्नः बिभ्रत्सु मानिकान्यपि हृदयं भुवनप्रभोर्हरति चरणादिकुण्डलान्त प्रकृष्टसौन्दर्यगायनीरेताः अङ्गीकरोतु शम्भो लम्भोजदृगात्मजस्य आर्या इति श्रीभगवन्महर्षिरमणान्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृता उमासहस्रे एकादशस्तवकः।